श्रीविघ्नेशपुराणसारमुदितं व्यासाय दात्रा पुरा तद्गण्डं प्रथमं महागणपतेश्चोपासनाख्यं यथा संहर्तुं त्रिपुरं शिवेन गणपस्यदौ कृतं पूजनम् कर्तुं सृष्टिमिमां स्तुतः सवितिना व्यासेन बुद्ध्याप्तये सङ्गष्ट्याञ्च विनायकस्य च मनोस्थानस्य तीर्थस्य वै दुर्वाणा महिमेदि भक्तिचरितं तत्पार्थिवस्यार्चनम् तेभ्यो यैर्यपदीप्सितं गणपतिस्तत्प्रदुष्टो दधौ ता सर्वा न समर्थ एवं कथितुं ब्रह्मा कुतो मानवः क्रीडाकाण्डमधो वधे कृतयुगे शेदच्छविकाश्यपः सिंहाङ्ग स विनायको दशभुजो भूत्वा ययौ हत्वा तत्र नरान्तकं तदनुजं देवान्तकं दानवम् त्रेतायां शिवानन्दनो रसभुजो जातो मयूरेश्वर हत्वा तं कमलासुरं च सगणं सिन्धुं महादैत्यपम् पश्चात् सिद्धिमधीसुदे कमलजस्तस्मै ददौ विश्वसृक् द्वापारे तु गजाननो युगभुजो गौरीसुतसिन्दूरम् सम्मर्त्य स्वकरेण तं निजमुखे चाकुध्वजो लिप्तवान् गीताया उपदेश एव हि कृतो राज्ञे वरेण्याय वै तुष्टायात च धूम्रकेतुर्विभो विप्रसधर्मार्थिक अश्वाङ्गोदिभुजसितो गणपतिर्म्लेच्छान्दकस्वर्णदः क्रीडाकाण्डमिदं गणस्य हरिणा प्रोक्तं विधात्रे पुरा एतच्च लोकसु पञ्चकं प्रतिदिनं भक्त्वा पठेद्य पुमान् निर्वाणं परमं व्रजेत् स सकलान् भुक्त्वा सुभोगानपि